महाशास्ता महादेवो महादेवसुतोऽयं लोककर्ता लोकभर्ता लोकहर्ता परात्परः त्रिलोकरक्षको धन्वी तपस्वी भूतसैनिकः मन्त्रवेदी महावेदी मारुतो जगदीश्वरः लोकाध्यक्षो वेङ्गणीः श्रीमान् प्रमेय पराक्रमः सिंहारूरो गजारूरो हयारूरो महेश्वरः नानाशस्त्रधरो नरघो नानाविद्या विशारदः नानारूपधरो वीरो नानाप्राणिनिषेवितः भूतेशो भूतितो भृत्यो भुजङ्गाभरणोज्ज्वलः इक्षुधन्वी पुष्पबाणो महारूपो महाप्रभुः मायादेवी सुतो मान्यो महनीयो महागुणः महाशैवो महारुद्रो वैष्णवो विष्णुपूजकः विघ्नेशो वीरभद्रेशो भैरवो षण्मुखप्रियः मेरुशृङ्गसमासीनो मुनिसङ्घनिषेवितः देवो भद्रो जगन्नाथो गणनाथो गणेश्वरः महायोगी महामायी महाज्ञानी महास्थिरः देवशास्ता भूतशास्ता भीमः सपराक्रमः नागहारो नागकेशो व्योमकेश सनातनः सगुणो निर्गुणो नित्यो नित्यतृप्तो निराश्रयः लोकाश्रयो गणाधीश चतुष्षष्टिकलामयः ऋग्यजुस्समधर्मात्मा मल्लकासुरभञ्जनः त्रिमूर्तिदैत्यमथनः प्रकृतिपुरुषोत्तमः कालज्ञानी महाज्ञानी कामदकमलेक्षणः कल्पवृक्षो महावृक्षो विद्यावृक्षो विभूतिदः संसारतापविच्छेत्तापसुलोकभयङ्करः रोगहन्ता प्रणदाता परगर्वविभञ्जनः सर्वशास्त्रार्थतज्ञो नीतिमान् पापभञ्जनः पुष्कलापूर्णा संयुक्तः परमात्मा सताङ्गतिः अनन्तादित्यसङ्काशः सुब्रह्मण्यानुजो बली भक्तानुकं